अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। श्री भगवान् उवाच। इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते। एतत् यः वेत्ति तं प्राहुः क्षेत्रज्ञः इति तद्विदः। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं शरीरं कौन्तेय। इदं शरीरं कौन्तेय। क्षेत्रमित्यभिधीयते। क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः। एतद्यो वेत्ति तं प्राहुः। क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः।